ध्यायामि आवाहयामि नवरत्नमासनार्जनतो अक्षदान् समर्पयामि हरिद्रकुङ्कुमान् समर्पयामि आभरणार्जन अक्षदान् समर्पयामि परिमळ श्रीचंदनं समर्पयामि కొంచెం గంధం వేయండి నమస్కారం చేసుకుని రెండు అక్షరాలు వేసి నమస్కారం చేసుకోండి గోదావరి దేవ్యే నమః అక్కడ స్వీట్లో ఉన్నదిలో ముగ్గురు కలిపి స్వీట్లో गोदावरी देव्ये नमः ओम यज्ञमेकमेन्द्रदेवाः गोदावरी देव्ये नमः गोदावरी देव्ये नमः यज्ञमेकमेन्द्रदेवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानसुजन्तत्रपूर्वे साध्यासन् देवाः गोदावरी देव्ये नमः यज्ञमेकमेन्द्रदेवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानसुजन्ते यत्र पूर्वे साध्यासन् देवाः गोदावरी देव्ये नमः अक्षतान् समर्पयामि पादयोः पाद्यं समर्पयामि अभ्यर्धनमुख आत्मनाभ्येन अक्षतान् समर्पयामि भवे भवेन पादयोः पाद्यं समर्पयामि आभरणं समर्पयामि श्री गोदावरी देव्ये नमः एवं वस्त्राणि वसा वसा देवरुच्चद्रामन्तवस गोदावरी देव्ये नमः अभ्यस्त्राः सहस्राण्यशपदनासुर्गाः पुमः अनः अभिचन्द्रवर्तवेन हरण्याभ्य स्वाहान् जागरणस्थलम्मा तेच्చుకోలేదా जागरणस्थलम् नमः इति पुष्पमालिका सकलाभरणं मरदक्का मम कोतिर्निधि पुष्पेन नाशयाम्यः अभूषणमध्येन सर्वाधिकग्रहच्छपवेतनं समर्पयामि जातवेदसहितेः हरिद्रकुङ्कुमे जैवासिन्दूरकब्जललानितो सौभाग्यद्रव्य सर्वस्व गृहाण गोदावरी देव्ये नमः हरिद्रचूर्णं नमः